चलो शुरू करो। उपस्थितेभ्यः सर्वेभ्यः प्रणामः। अहं शोभकुमारी द्वादश कक्षां पाठं। सर्वप्रथमं भवद्भ्यः सर्वेभ्यः स्वतन्त्रदिवसस्य हार्दिक शुभकामनाः। अद्य वयं सर्वे अत्र दिवसस्य नवसप्ततितमं स्वतन्त्रदिवसम् आचरामः। अद्य वयं सर्वे अतीव आनन्देन यस्य दिवसस्य उत्सवं कुर्मः। यतोहि अस्माकं देशः सप्तचत्वारिंशत्यधिक एकोनविंशतितमे नववर्षे फटाफट निपटा अनेके स्वतंत्र प्राप्ते पूर्वम् अस्माकं देशः चिरकालात् आज्ञानन्तः आसीत्। अनेके स्वतंत्र सेनानी देशस्य मुक्तिं कर्तुं स्वप्राणान् त्यागं कृतवन्तः। येषु सुभाष चंद्र बोस, चंद्रशेखर, भगत सिंह, वल्लभभाई पटेल प्रमुख आसन्। स्वतंत्र प्राप्तम् अस्माकं देशः विश्वस्य बृहत्तमः लोकतान्त्रिक देशः अभवत्। भारतं विश्वस्य सर्वोत्तम देशः अस्माकं कर्तुं च अस्माकं दायित्वम् अस्ति। सर्वेषां धन्यवादः। जयतु संस्कृतं, जयतु भारतम्।